ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य संज्ञाप्रकरणे वयं स्मः। तस्मिन् प्रकरणे तत्र सप्तविंशः पाठः गतः पाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः ये तावत् सन्ति वर्णाः तेषां वर्णानां स्थानयत्नविवेकस्य उपसंहारः कृतः। तत्रापि विशेषेण बाह्यप्रयत्नानां चर्चा प्रचलन्ती आसीत्। तां चर्चामादाय अस्माभिः तत्र विचारः कृतः, कस्य कस्य वर्णस्य कः कः यत्नः, कः कः बाह्ययत्नः भवति अथवा बाह्यप्रयत्नः भवति इति विस्तरेण तत्र विचारितम्। ततश्च तत्र अग्रे आभ्यन्तरप्रयत्नाः ये उक्ताः आसन्, स्पर्शादीनाम् एते आभ्यन्तरप्रयत्नाः भवन्ति, ते स्पर्शादयः वर्णाः के इत्यपि ज्ञातं। कादयो मावसानाः स्पर्शाः इत्यादिभिः पङ्क्तिभिः। ततः जिह्वामूलीय उपमानीयानाम् अपि उच्चारणस्थानविषये चर्चा कृता। अनुस्वारस्य विसर्गस्य च विषये अपि ज्ञातम् उच्चारणस्थानसन्दर्भे। ततः परम् अस्माभिः वार्तिकं पठितं। ऋलु वर्णयोर्मितः सावर्ण्यं वाच्यम्। इदं वार्तिकं पूर्णतया तु न पठितं, परन्तु एतस्य वार्तिकस्य अस्माभिः पदच्छेदः, केवलः पदच्छेदः पठितः। तत्र ऋवर्णस्य लृ वर्णस्य अस्य उच्चारणस्य पुनः उच्चारणं किमर्थं कृतवान्, यतः लृ इति उच्चारणम् असाधु, लृ इति उच्चारणीयम्। अस्तु, तत्र च कारणम् अस्माभिः पूर्वमेव लृतुलसानां दन्ताः इति सूत्रपठनसमये उक्तमेव। अस्तु, इदानीं तत्र अधुना अग्रे तस्य वार्तिकस्य यानि यानि समस्तपदानि सन्ति तेषां समस्तपदानां विग्रहः कर्तव्यः वर्तते। एकमेव समस्तपदम् अस्ति, तस्य विग्रहः द्रष्टव्यः वर्तते। तत् पश्यामः वयं। परन्तु किमुक्तमासीत् नाम ऋवर्णस्य लृवर्णस्य च तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन सूत्रेण सवर्णसंज्ञा न प्राप्यते इति कृत्वा अत्र सवर्णसंज्ञार्थम् इदं वार्तिकम् आरभ्यते। अतः सूत्रेण सवर्णसंज्ञायाम् अप्राप्तायाम् इदं वार्तिकम् आरब्धमिति गतपाठे अस्माभिः ज्ञातम्। इदानीं तत्र पाठस्य आरम्भः भवति अष्टाविंशतितमः पाठः आरब्धः भवति। अस्मिन् पाठे एतं वार्तिकमादाय तत्र विचारः करिष्यते। तत्र कथयति, अस्माभिः अन्तिमा पङ्क्तिः व्याख्यायाः का पठिता आसीत् इति चेत् एतद्विचारसम्बद्धा एव तत्र अन्तिमा पङ्क्तिः अथवा एतद्विचारसम्बद्धा प्रथमा च पङ्क्तिः पठिता आसीत्। कथं ऋलुवर्णयोः मूर्धदन्तात्मकभिन्नस्थानकत्वात् सवर्णसंज्ञायाम् अप्राप्तायां ऋकारलुकारयोः सवर्णविधिः
इति तद्विधायकं वार्तिकम् अर्थतः सङ्गृह्य पठति। ऋलुवर्णयोः मिथः सावर्ण्यं वाच्यम्। अर्थात् महाभाष्ये तत्र ऋकार लुकारयोः सवर्णविधिः एवं रीत्या भाष्ये वार्तिकं पठितं वर्तते। तस्य वार्तिकस्य अत्र एवं रीत्या नाम सः स्वशब्दैः पठनं कुर्वन्नस्ति, नाम तस्य वार्तिकस्य अर्थतः सङ्कलनं कृत्वा सः पठनं कुर्वन्नस्ति इति अपि विषयः अस्माभिः गतपाठे पठितः। अस्तु, इदानीम् अस्माभिः वार्तिकस्य यः पदच्छेदः दृष्टः, ऋलुवर्णयोः इति एकं पदं तत्र षष्ठ्यन्तं यत् पठितं, तस्य षष्ठ्यन्तस्य पदस्य तत्र विग्रहः अस्माभिः द्रष्टव्यः वर्तते। यद्यपि तस्य सामान्येन अर्थं तु वयं जानीमः। कः अर्थः? ऋ इति वर्णस्य ल इति च वर्णस्य मिथः अर्थात् परस्परं सावर्ण्यं वक्तव्यं, नाम सवर्णसंज्ञा वक्तव्या इत्यर्थः। समीचीनम्। आम्, तर्हि तत्र ऋलुवर्णयोः इत्यस्य पदस्य भवति विग्रहः एवं। कथम् इति चेत् आच आच रलौ। समीचीनं। तत्र प्रथम आशब्दः यः वर्तते, आ इति प्रथमं पदं यद्दृश्यमानं वर्तते, तेन प्रथमेन पदेन ऋ शब्दः गृह्यते। नाम ऋ शब्दस्य प्रथमाविभक्तेः एकवचनं भवति इदं पदम् आ इति। यथा पितृ इति शब्दस्य प्रथमाविभक्तेः एकवचने किं पदं भवति? पिता। तद्वद् अत्रापि ऋ इति शब्दस्य प्रथमाविभक्तेः एकवचने किं पदं भवति? आ इति। तदनन्तरं किमुक्तम्? आच आच। द्वितीयः यः आ इति दृश्यते, सः आ, तद् आ इति पदं यद्भवति तस्य मूलशब्दः कः? ल इति। अनयोः समाहारः न इतरेतरयोगद्वन्द्वः। अनयोः इतरेतरयोगद्वन्द्वसमासः यदा क्रियते तदा विग्रहः कथं सम्भवति? रलौ एवं सम्भवति। समीचीनं। साक्षात् तथा यथा रामश्च कृष्णश्च रामकृष्णौ इति यथा भवति तद्वत् आच आच रलौ इति भवति। एवं किल? एवं तर्हि तत्र ऋ अपि च ल अनयोः प्रथमाविभक्तेः एकवचने भेदः न भवति। एतौ समानौ भवतः। प्रथमाविभक्तेः एकवचने, द्विवचने बहुवचने तु कदाचित् तत्र भेदः अपि भवितुम् भवत्येव। अस्तु, अग्रे पश्यन्तु किं कथयति। आच आचरलौ इत्यस्य स्पष्टतां कुर्वन् अग्रे कथयति। ऋशब्दस्य ऋशब्दस्य ल शब्दस्य च आ इति प्रथमा एकवचनं। समीचीनं। नाम प्रथमाविभक्तेः एकवचने समानमेव रूपं भवति इत्यर्थः। सम्यक्। अग्रे कथयति। ऋ ल औ इति स्थिते, नाम समासस्य भवतां सामान्यः परिचयः यदि स्यात् तर्हि तत्र आदौ लौकिकविग्रहः भवति। अत्र यथा लौकिकविग्रहः अस्माभिः कृतः द्वन्द्वे यथा क्रियते, कः लौकिकविग्रहः अत्र कृतः? आच आच रलौ इति। समीचीनम्। अलौकिकविग्रहः तर्हि कथं भविष्यति? ऋ सु ल सु इति अलौकिकविग्रहः भविष्यति। तदनन्तरं चार्थे द्वन्द्वः इत्यनेन समासः, प्रातिपदिकसंज्ञा सुब्लुक्। सुब्लुकः परं का अत्र मूलस्थितिः अवशिष्टा भवति? यथा रामश्च कृष्णश्च इत्यस्य समासानन्तरं का स्थितिः लभ्यते? रामकृष्ण। रामकृष्ण इत्यस्मात् अस्माभिः औ इति प्रत्ययः क्रियते। वृद्ध्यादिकार्यं कृत्वा रामकृष्णौ इति पदं निर्मीयते किल? एवमेव अत्रापि ऋ ल इति एतत् यत् पदद्वयं वर्तते तत्र
नाम इदम् अवशिष्टं भवति। नाम समासे विग्रहानन्तरं सुब्लुकञ्च विधाय ऋ लृ इति अवशिष्टं भवति। नाम अनयोः समासः अस्माकं सविधे लब्धः भवति। अस्मात् समासपदात् तत्र प्रत्ययः विधीयते। प्रथमाविभक्तेः द्विवचने औ इति प्रत्ययः। समीचीनं। तर्हि ऋलृ औ इति स्थितौ वयं स्मः। तदनन्तरं कथयति इति स्थिते लकारस्य ऋतोङि सर्वनामस्थानयोः इति गुणः अकारः। समीचीनम्। एकं सूत्रं शब्दाधिकारप्रकरणे अस्माभिः पठिष्यते। लृ इति सूत्रं। समीचीनं। तस्य नैव सूत्रं किं पठिष्यते? ऋतोङि सर्वनामस्थानयोः इति सूत्रं शब्दाधिकारप्रकरणे पठिष्यते। तेन सूत्रेण ऋकारस्य स्थाने तत्र गुणः विधीयते। अत्र लृ इति यः वर्णः वर्तते तस्य लृ वर्णस्य स्थाने गुणविधानं क्रियते। समीचीनं। तर्हि यद्यपि सूत्रे भवन्तः पश्यन्ति ऋतः एव गुणः तत्र उक्तः वर्तते। सूत्रं पश्यन्तु। गुणविधायकं सूत्रं किं वर्तते? ऋतोङि सर्वनामस्थानयोः इति अस्ति गुणविधायकं सूत्रम्। एतेन सूत्रेण ऋतः एव स्थाने तत्र गुणः उक्तः वर्तते। नाम ऋ वर्णस्य एव स्थाने गुणः उक्तः वर्तते। परन्तु अस्माकं सविधे तु का स्थितिः लब्धा वर्तते? सुब्लुकं कृत्वा समासं सुब्लुकञ्च कृत्वा ऋ लृ इति स्थितिः लब्धा वर्तते। एतस्यां स्थितौ लृ वर्णस्य स्थाने एतेन गुणः उच्यमानः वर्तते। कथं? सूत्रे तु ऋतः एव स्थाने, अर्थात् ऋकारस्य एव स्थाने गुणः उक्तः दृश्यते। लृ वर्णस्य स्थाने गुणः कुतः एतेन भवितुम् अर्हति इति चेत् ऋ अपि च लृ अनयोः द्वयोः वर्णयोः साम्यादेव अत्र तत्र ऋतः इत्यनेन तत्र लृकारस्यापि ग्रहणं भवति। तद् साम्यं च कथं, सवर्णता च कथम्, एतेनैव वार्तिकेन यद्वार्तिकम् अस्माभिः अत्र पठ्यमानम् अस्ति। अस्तु। तर्हि ऋतोङि सर्वनामस्थानयोः इत्यनेन सूत्रेण अकारः गुणः विधीयते। नाम अ इति गुणः विधीयते। समीचीनं। तर्हि स च कथयति अग्रे उरण् रपरः इति लपरस्सन्नेव प्रवर्तते। तत्र ऋ लृ औ इत्यवस्थायां ऋतोङि सर्वनामस्थानयोः इत्यनेन सूत्रेण लृ स्थाने अ इति गुणः लब्धः। गुणवर्णेषु अ इति अन्यतमः भवति। स्थानसाम्यात् अ इति लभ्यते। का स्थितिः जायते? स च अ तत्र रिक्तः न आयाति, परन्तु रेफम् अपि स्वीकृत्य आयाति। तेन सह रेफम् अपि कः प्रेषयति? तत् सूत्रं भवति उरण्रपरः। उरण्रपरः इति सूत्रं तत्र उरणरपरः अणरपरः उरण्रपरः इति सूत्रं प्रेषयति। उरण्रपरः इति सूत्रं विस्तरेण अस्माभिः अग्रे पठिष्यते। अस्तु। तर्हि अत्र अकारः एव लृ वर्णस्य स्थाने न आयाति, अपि तु लृ वर्णः अपि तेन सह आगच्छति। अतः आहत्य लृ वर्णस्य स्थाने अल् इति गुणः भवति। तर्हि का स्थितिः तत्र जायते? ऋ अल् औ इति। समीचीनं। ऋ अल् औ इत्यवस्थायाम् अग्रे कथयति ऋकारस्य यणादेशो रेफः। नाम अत्र यः ऋवर्णः वर्तते तस्य ऋवर्णस्य स्थाने यणादेशः भवति। स च यणादेशः कः? रेफः भवति इत्यर्थः। नाम प्रथमः ऋवर्णः यः अस्ति तस्य इको यणचि इत्यनेन र इति वर्णः आयाति। तर्हि का स्थितिः जायते? ऋ अल् औ मेलयामः यदि रलौ इति सिद्ध्यति। समीचीनं। तर्हि रलौ इत्यस्य कः अर्थः? अर्थात् ऋवर्णः अपि च लृवर्णः। अतः आच रलौ एवं रीत्या तत्र विग्रहं कृत्वा अस्माभिः अर्थः अवगम्यते। अस्तु। किमर्थम् अस्माभिः रलौ इति साधनीयं वर्तते इति चेत्
तत्र ऋलुवर्णयोः इति यद् षष्ठ्यन्तं पदम् उपरि मूले उक्तं वर्तते ग्रन्थकारेण, तस्य षष्ठ्यन्तस्य पदस्य अर्थः खलु ज्ञातव्यः। अर्थः यदि ज्ञातव्यः तर्हि तत्र तस्य पदस्य विग्रहः खलु कर्तव्यः। अस्माकं तु सूत्रस्य व्याख्यानस्य कश्चन प्रकारः अस्ति खलु, पूर्वमेव सः प्रकारः उक्तः अस्ति खलु, यद् तत्र पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना पूर्वपक्षोऽथ समाधानं षड्विधं व्याख्यानलक्षणम् इति। अतः अत्र अस्माभिः पदच्छेदानन्तरं पदार्थोक्तेः परमिदानीं विग्रहः उच्यमानः वर्तते। समीचीनम्। तर्हि रलौ इत्यनेन किं ग्राह्यं? ऋवर्णः लृवर्णश्च। समीचीनम्। अग्रे कथयति रलौ च तौ वर्णौ, रलौ च तौ वर्णौ च ऋलुवर्णौ इति। नाम इदानीं ऋलुवर्णौ इत्यत्र कर्मधारयः क्रियते। पश्यन्तु, सर्वादौ अत्र मूले अस्माभिः द्वन्द्वसमासः कृतः। क्रमशः पश्यन्तु। अपि च एतादृशप्रक्रियाक्रमः यदा याति तदा भवन्तः निश्चयेन तत्र टिप्पणीपुस्तिकां लेखनीं च स्वीकृत्य पुस्तके टिप्पणीपुस्तिकायां लिखन्तः पङ्क्तीः इमाः अवगच्छन्ति अथवा अवगन्तुं प्रयतन्ते इति अहं भावयामि। यदि एवं कुर्वन्ति तर्हि भवतां तत्र सरलता काचित् भवति। अस्तु। तर्हि किं कथयति? रलौ च तौ वर्णौ च मया कः विषयः आरब्धः आसीत्? आदौ अस्माभिः अत्र इतरेतरयोगद्वन्द्वसमासः कृतः। कयोः तत्र शब्दयोः मध्ये इति चेत् ऋ इति शब्दे लृ इति च शब्दे तत्र इतरेतरयोगद्वन्द्वं कृत्वा पदं किं निर्मितं? रलौ। रलौ तर्हि इत्यस्य कः अर्थः अस्माभिः ज्ञातः? आच आच, अर्थात् ऋवर्णः लृवर्णश्च। यथा रामश्च कृष्णश्च रामकृष्णौ, तद्वद् ऋ च लृ च रलौ इति भवति। समीचीनम्। अधुना एतं द्वन्द्वं स्वीकृत्य, नाम रलौ इति द्वन्द्वसमासस्थं पदं स्वीकृत्य अस्माभिः कर्मधारयसमासः क्रियते। तत्रुच्यते रलौ च तौ वर्णौ च ऋलुवर्णौ इति। अधुना अत्र कर्मधारयः अस्ति। रलौ च तौ, यथा कृष्णश्चासौ सर्पश्च कृष्णसर्पः, अथवा तत्र नीलञ्चैतत् कमलञ्च नीलकमलम्, अथवा नीलञ्चैतत् उत्पलञ्च नीलोत्पलम् इत्यादीनि उदाहरणानि यथा साध्यन्ते तद्वद् अत्रापि किं कथयति? रलौ च तौ वर्णौ च ऋलुवर्णौ इति कथयति। समीचीनं। तयोः ऋलुवर्णयोः इति एवं रीत्या अस्य विग्रहः अत्र क्रियते। नाम यद् वार्तिके मूले पठितं ऋलुवर्णयोः इति। तर्हि अत्र यदि नाम ऋलुवर्णयोः इत्यत्र यदि समासः वक्तव्यः, नाम कः समासः अस्मिन् पदे अस्ति, तर्हि अत्र समासकथनस्य कश्चन प्रकारः भवति विशिष्टः। पश्यन्तु, अत्र अस्माभिः आदौ कः समासः कृतः इति चेत् ऋलु अनयोः वर्णयोः द्वन्द्वसमासः कृतः। तत्रापि इतरेतरयोगद्वन्द्वः कृतः। समीचीनं। ततः अस्माभिः अत्र कः समासः कृतः इति चेत् कर्मधारयसमासः कृतः। रलौ च तौ वर्णौ च ऋलुवर्णौ, एवं रीत्या कर्मधारयः अत्र अस्माभिः कृतः। तर्हि वस्तुतः अत्र मुख्यतया कर्मधारयसमासः अस्ति, परन्तु कर्मधारयस्य अपि अन्तः अत्र द्वन्द्वसमासः अस्माभिः आदौ दृष्टः। अर्थात् कर्मधारयस्यापि अत्र गर्भे नाम अन्तः तत्र द्वन्द्वसमासः वर्तते। अतः अत्र वयम् एवं कथयामः यद् अत्र द्वन्द्वगर्भः कर्मधारयः वर्तते। नाम अत्र कीदृशः कर्मधारयः वर्तते? द्वन्द्वगर्भः कर्मधारयः वर्तते। अर्थात् द्वन्द्वः गर्भे अस्ति यस्य, सः द्वन्द्वगर्भः।
अतः आहत्य अत्र यदि समासः वक्तव्यः कर्मधारयसमासः अत्र अस्ति इत्यपि वक्तुं शक्नुमः, परन्तु अधिकस्पष्टतायै तत्र इत्थम् उच्यते, द्वन्द्वगर्भकर्मधारयः अत्र समासः वर्तते इति कश्चन समासकथनस्य परिपाटी अत्र मया उच्यते। एषा च परिपाटी अस्माभिः अग्रे अपि तदा तदा वक्ष्यमाणा भविष्यति। अतः अग्रेपि तदा तदा यथा यथा एतादृशाः विग्रहाः आगमिष्यन्ति तत्तत्समये अहं भवतां कृते वदन् भविष्यामि। एवञ्च पुनः पुनः एतादृशस्य विषयस्य अथवा एतादृशस्य विग्रहस्य श्रवणेन तत्र भवतां काचित् शास्त्रीयायाः भाषायाः संस्कारः बुद्धौ आरूढः भविष्यति, उपविष्टः भविष्यति, येन तत्र शास्त्रस्य गभीराणाम् अपि पङ्क्तीनाम् अवगमने, कदाचित् दीर्घाणाम् अथवा क्लिष्टानाम् अपि पङ्क्तीनाम् अवगमने भवतां सामर्थ्यं निर्मितं भविष्यति। अस्तु, तर्हि किं कथयति अग्रे पश्यन्तु। तयोः, तयोः कयोः इति चेत् ऋलुवर्णयोः इति। मिथः, मिथः अर्थात् तस्य अर्थं स्वयमेव कृत्वा अग्रे कथयन् अस्ति। परस्परं, तयोः परस्परं सावर्ण्यम् अर्थात् सवर्णत्वम् अर्थात् सवर्णसंज्ञा वक्तव्या, नाम सावर्ण्यं वक्तव्यम् इति वार्तिकेन उच्यते। अग्रे कथयति, तुल्यास्य सूत्रेण अर्थात् तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन सूत्रेण तदलाभात् नाम तस्य अलाभात्, लाभः नाम प्राप्तिः, डुलभष्प्राप्तौ इति धातोः घञ् इति प्रत्ययविधानेन लाभ इति शब्दः भवति सिद्धः। समीचीनं। तर्हि कथयति, तुल्यास्य सूत्रेण तदलाभात् नाम तस्य अलाभात्, कस्य अलाभात् कस्य प्राप्तिः न जायमाना अस्ति अत्र तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन सूत्रेण इति चेत् सावर्ण्यस्य, कयोः मध्ये सावर्ण्यस्य लाभः न जायमानः अस्ति, लाभः अर्थात् प्राप्तिः इति चेत् ऋलुवर्णयोः तत्र सावर्ण्यस्य प्राप्तिः सूत्रेण न जायमाना अस्ति। कुतः न जायमाना अस्ति अनयोः वर्णयोः सावर्ण्यस्य प्राप्तिः इति चेत् उभयोः अपि आभ्यन्तरप्रयत्नस्तु समानः, परन्तु बाह्यस्य प्रयत्नस्य अस्ति तत्र भेदः। नैव क्षन्तव्यः, आभ्यन्तरप्रयत्नस्तु समानः, परन्तु उच्चारणस्थानस्य अस्ति तत्र कश्चन भेदः। अतः तं भेदं पुरस्कृत्य एव अत्र तुल्यास्य प्रयत्नम् इति सूत्रेण तत्र सवर्णसंज्ञायाः प्राप्तिः न जायमाना अस्ति इति कृत्वा अस्य वार्तिकस्य आरम्भः कृतः। सवर्णसंज्ञायाः भिन्नानि प्रयोजनानि तु अनुपदम् एव वक्ष्यन्ते, अग्रे आगमिष्यन्ति। अस्तु, अग्रे कथयति, तुल्यास्य तदेव तस्यामेव पङ्क्तौ स्मः। तुल्यास्य सूत्रेण तदलाभात् नाम सावर्ण्यस्य अलाभात् इति सूत्रकारः शिक्ष्यते, नाम सूत्रकारस्य कृते काचित् शिक्षा दीयते। केन? वार्तिककारेण। यद् भोः अत्र सवर्णसंज्ञायाः प्राप्तिः नास्ति, परन्तु सवर्णसंज्ञा अनयोः अपेक्षिता, अतः अनयोः अत्र सवर्णसंज्ञा कर्तव्या इति सूत्रकारस्य कृते उच्यते। शिक्षविद्योपपादाने प्रायः इति अर्थे भवति धातुः, अतः तस्य कृते विद्यायाः ग्रहणं कारयति कः? वार्तिककारः इति वार्तिककारः न कथयति, इति व्याख्याता कथयति। वार्तिककारः सूत्रकारं शिक्षयेत् न शिक्षेत् इति युज्यते वा न वा इति तु द्रष्टव्यं। कुतः? यतः वैयाकरणानां कश्चन सिद्धान्तः तत्र सूत्रकारेण
तस्य तस्य विषयस्य इङ्गितं क्रियते। अतः तस्य इङ्गितस्य चेष्टितस्य अवगमनेन एव अस्माभिः तत्सम्बद्धः अवशिष्टः विषयः यदि तेन नापि उक्तः सः स्वबुद्धिबलात् अस्माभिः अवगन्तव्यः, प्राप्तव्यः। तावद्वा अनुसन्धानम् अस्माभिः कर्तव्यं। सः तु महर्षिः, ऋषिः, पाणिनिः एतावत् साधितवान्, समग्रमपि वाङ्मयं मुष्टौ उपनिबद्धवान्। समीचीनं। परन्तु अस्माकमपि किमपि कार्यमस्ति खलु। तच्च कार्यं वार्तिककारेण महर्षिणा पतञ्जलिना तदुत्तरवर्तिभिः पाणिनेः शिष्यैः कृतम्। अतः पाणिनिः शिक्षितुं न शक्यते इति अस्य वचनस्य तत्र तथा सङ्गतिः मया तु न क्रियते। नाम अस्य शिक्ष्यते इति इत्यस्य कृते, नाम सूत्रकारः शिक्ष्यते इति यदुच्यते, नाम सूत्रकारस्य कृते शिक्षा दीयते वार्तिककारेण इत्यत्र किमपि पदान्तरं प्रयोक्तव्यम् अथवा इति सूत्रे उक्तः अभावः पूर्यते इति वा तत्र कथनीयम्। अस्तु, तत्र यदि एतेषां मते एवम् अस्ति यत् सूत्रकारस्य कृते शिक्षादानम् अत्र क्रियमाणं वर्तते, तर्हि एतेषां मतानुसारं तु अस्माभिः पङ्क्तेः समन्वयनं कृतम् एव। परन्तु तत्र प्रकारान्तरेण एव अस्माभिः तत्र दृष्टिः स्थापनीया। सूत्रकारः परिपूर्णः वर्तते इत्येव तत्र वक्तव्यं। यतः ऋषिः कदापि अपूर्णः न भवति, सः तस्य आर्षत्वं भवति, तस्य वचनस्य आर्षत्वं भवति। यदि कश्चन विषयः तेन नापि उक्तः तर्हि तस्य वचनस्य तस्य परिज्ञानं नास्ति इति अस्माभिः न अवगन्तव्यम्। अस्तु, अग्रे कथयति। उक्तानुक्तदुरुक्तचिन्तनात्मकं हि वाक्यम् इति। समीचीनं। चिन्तनात्मकं हि वार्तिकं, वार्तिकस्य लक्षणम् उच्यते। मया गतपाठे अपि भवतां कृते तत्र इदम् उक्तमासीत् यत् तत्र वार्तिकं यत्र आगमिष्यति तत्र वयं वार्तिकस्य किं लक्षणं भवति इत्यस्मिन् विषये अपि चर्चां करिष्यामः। तत्र पाराशरोपपुराणे, पाराशर इत्याख्ये उपपुराणे किञ्चन वचनं, कश्चन श्लोकः, काचित् कारिका लभ्यते। तत्र वार्तिकस्य लक्षणम् उक्तं वर्तते। पश्यन्तु, अत्र पादटिप्पण्याम् एषः सम्पादकः, ग्रन्थस्य सम्पादकः लिखन्नस्ति। किं लिखति? उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञा विचक्षणाः इति। इदं वार्तिकस्य लक्षणं भवति। एतेन स्पष्टं भवति वार्तिकं नाम किम् इति। एतेन च इदमपि स्पष्टं भविष्यति यत् वार्तिकं तत्र सूत्रकारस्य कृते शिक्षां दातुं रच्यते वा अथवा तस्य प्रयोजनान्तरं भवति वा। अस्तु, तर्हि तत्र कथयति। वार्तिकं पश्यन्तु। उक्तानुक्तदुरुक्तानाम्, उक्तश्च अनुक्तश्च दुरुक्तश्च उक्तानुक्तदुरुक्ताः तेषाम् उक्तानुक्तदुरुक्तानाम् इति अत्र इतरेतरयोगद्वन्द्वः वर्तते। श्लोकस्य द्वितीयः पादः चिन्ता यत्र प्रवर्तते इति। नाम यत्र, यस्मिन् स्थाने अथवा यस्मिन् वाक्ये, यस्मिन् सूत्रविशेषे अथवा यस्मिन् पदसमुदाये चिन्ता, चिन्तार्थात् चिन्तनं प्रवर्तते, तं ग्रन्थं वार्तिकं प्राहुः। नाम सः ग्रन्थः वार्तिकं भवति इति वार्तिकज्ञाः विचक्षणाः कथयन्ति। विचक्षणाः नाम विद्वांसः,
तत्र कोविदः अथवा शास्त्रपण्डिताः इत्थं रीत्या कथयन्ति। अर्थात् पश्यन्तु, उक्तानुक्तदुरुक्तानां नाम यः विषयः सूत्रकारेण उक्तः अस्ति समीचीनं तं विषयम् आदाय, अथवा यः विषयः सूत्रकारेण अनुक्तः अस्ति नाम न उक्तवान् सः, सामान्यत्वान् न उक्तवान् स्यात्, अथवा तस्य निर्देशमात्रम् एव तेन कृतं स्यात्। अनुक्तानां पुनः कथयति दुरुक्तानाम्, अथवा कश्चन विषयः तेन उक्तः परन्तु सः विषयः ईषत् क्लिष्टः वर्तते, नाम तथा सः विषयः सुदृढः नास्ति, एवं किल। अतः क्षन्तव्यः, सुदृढः तु अस्ति परन्तु सरलः नास्ति सः विषयः, तथा दुरुक्तः नाम दुश्शकतया उक्तः वर्तते, अपि च बुद्धौ तथा झटिति न प्रविशति, अथवा अभिप्रायः न ज्ञायते सामान्येन अध्येत्रा, नाम अत्र अस्मिन् वचने सूत्रकारेण किं वक्तुम् इष्यते इति यदा न ज्ञायते, तर्हि एतादृशानां त्रिविधानां सूत्रकारेण उक्तानां विषयाणां यत्र यस्मिन् वाक्ये चिन्तनं प्रवर्तते तद् वाक्यस्वरूपं वार्तिकम् उच्यते इत्यर्थः। समीचीनं। तद् यथा अत्र एतेषु अनुक्तस्य उदाहरणं भवति इदं किं ऋ वर्णयोर्मिथः सावर्ण्यं वाच्यम् इति, नाम अत्र अनयोः द्वयोः वर्णयोः ऋवर्णस्य लृवर्णस्य च सवर्णसंज्ञा न उक्ता एव वर्तते, केन तत्र सूत्रकारेण, अतः तस्य चिन्तनम् अस्मिन् वाक्ये क्रियमाणं वर्तते। कस्मिन् वाक्ये? ऋलृवर्णयोः मिथः सावर्ण्यं वाच्यम् इत्यस्मिन् वाक्ये। तेन अयं विषयः अनुक्तः, तस्मात् सः न जानाति अथवा सः एतं विषयं न ज्ञापयति इति तु नास्ति। अग्रे तस्य तादृशः व्यवहारः निश्चयेन अस्माभिः शास्त्रे द्रष्टुं शक्यते, येन व्यवहारेण सः एतां व्यवस्थामपि ज्ञापयति, यत् ऋलृवर्णयोः मिथः सावर्ण्यं भवति। सा च व्यवस्था शास्त्रे स्वयमेव भवतां पुरतः अग्रे गत्वा उपस्थिता भविष्यति, तत्र अस्माभिः स्वयमेव एते विषयाः स्पष्टाः करिष्यन्ते, अथवा अस्माकम् एते विषयाः स्वतः एव स्पष्टाः भविष्यन्ति। अतः यत्र कुत्रापि अग्रे वार्तिकम् आगच्छति तत्र तत्र अस्माभिः इदं लक्षणम् अपि अवश्यं स्मर्तव्यं, नाम वार्तिकस्य किं लक्षणम् अस्ति, वार्तिकस्य लक्षणं यदा ज्ञातं भवति तदा एव तस्य किं प्रयोजनं तस्मिन् स्थले वर्तते, किमर्थम् इदम् अतिरिक्तं वचनं यत् पठ्यते यस्य नाम वार्तिकम् इति स्थापितं वर्तते, तस्य अत्र किं प्रयोजनम् इति विषयः अपि पूर्णतया स्पष्टः भवति यदि वयं तस्य शास्त्रस्य अथवा तस्याः संज्ञायाः लक्षणं स्फुटतया जानीयाम। अत्र वार्तिकमिति काचित् संज्ञा अर्थात् किञ्चन नाम वर्तते, तस्य लक्षणम् अस्माभिः इत्थं ज्ञातम् अस्तु। तमेव अभिप्रायम् आदाय मूले उक्तवान् व्याख्याता किम् उक्तवान्, उक्तानुक्तदुरुक्तचिन्तनात्मकं हि वार्तिकम्, नाम वार्तिकं यत्र उक्तस्य अनुक्तस्य अथवा दुरुक्तस्य चिन्तनं यत्र भवति तद् वार्तिकम् इत्युच्यते। समीचीनम्। एवञ्च एतावता अस्माभिः किं ज्ञातं यत् ऋ लृ अनयोः द्वयोः वर्णयोः अपि सवर्णसंज्ञा भवति। भवतु नाम अनयोः उच्चारणस्थानभेदः, सति उच्चारणस्थानभेदे अपि अनयोः सवर्णसंज्ञा भवत्येव इति वार्तिकद्वारा पठितं। समीचीनम्। अस्तु, तर्हि एतावत्पर्यन्तम् आहत्य तत्र केषां वर्णानां परस्परं सवर्णसंज्ञा भवति इति समग्रोऽपि सवर्णसंज्ञाविषयः अस्माभिः पठितः सूत्रेण वार्तिकेन च। तत्र तुल्यास्य प्रयत्नं सवर्णम्, अपि च ऋलृवर्णयोर्मिथः सावर्ण्यं वाच्यम्। इदानीं स्पष्टता काचित् कल्पना अस्माकं
बुद्धौ वर्तते यद् एतेषां वर्णानां मिथः परस्परं सवर्णसंज्ञा भवति। अयं च विषयः अत्रैव दार्ढ्येन स्थापनीयः, यतः अस्य स्पष्टता यदि नास्ति, नाम केषां वर्णानां के वर्णाः सवर्णिनः सन्ति इति यदि स्पष्टता नास्ति, तर्हि अग्रे यः विचारः अस्माभिः इदानीम् अचिरेण आरभ्यमाणः वर्तते, तस्य विचारस्य स्पष्टता अपि सुतरां न भवति। अस्तु, किं कथयति व्याख्याता तत् पश्यन्तु। अकारहकारयोरिति इति कथयति, एवं किल? पश्यन्तु मूले, अर्थात् मूले गत्वा पठन्तु अग्रिमं वाक्यम् इत्यर्थः। समीचीनं। कथयति, मूलस्थं वाक्यं पठामः एकवारम्। अकारहकारयोरिकारशकारयोर्कारशकारयोर्लुकारसकारयोश्च मिथः सावर्ण्ये प्राप्ते इति। अत्र पश्यन्तु, अकारहकारयोः इति प्रथमं पदं वर्तते, इकारशकारयोः इति द्वितीयं पदं वर्तते, ऋकारशकारयोः इति तृतीयं पदं वर्तते, लुकारसकारयोः इति चतुर्थं पदं वर्तते। व्याख्याता एतानि चत्वारि अपि पदानि क्रमशः व्याख्यान् अस्ति। अतः वयं पश्यामः, व्याख्यानं सरामः, अनुसरामः। किं कथयति? अकारहकारयोः इति नाम एतावतः एव उपरि मूले उक्तायाः पङ्क्तेः प्रथमस्य पदस्य एव समन्वयनं करोति। किं करोति? तत्र कथयति उभयोः नाम कयोः? अकारहकारयोः। कथयति कण्ठस्थानविवृतप्रयत्नसाम्यात् सावर्ण्यं प्राप्तम् इति। नाम एतद्द्वयं यद्वर्तते तदेव, नाम अनयोः वर्णयोः एकः यः वर्णः वर्तते, प्रथमः वर्णः अकारः, द्वितीयः कः? हकारः। कथयति उभयोः कण्ठस्थानविवृतप्रयत्नसाम्यात् सावर्ण्यं प्राप्तं। पश्यन्तु, नाम कण्ठस्य तत्र उच्चारणस्थानम् उभयोः कण्ठं वर्तते, प्रयत्नश्च उभयोः विवृतः वर्तते, एवं खलु? कथं? तत्र अकुहविसर्जनीयानां कण्ठः इति उक्तं खलु? तत्र अकारः अपि अस्ति, हकारः अपि अस्ति। अपि च किं कथयति अग्रे? विवृतप्रयत्नसाम्यात्, नाम अनयोः आभ्यन्तरप्रयत्नः अपि एक एव, सः कः? विवृतः। उक्तं खलु पूर्वं शिक्षावचने किं? विवृतम् ऊष्मणां स्वराणां च इति, एवं खलु? तर्हि ऊष्मवर्णानाम् अत्र तत्र ऊष्मवर्णाः के? शशसहाः ऊष्माणः इति खलु पठितं? तस्मिन् हकारः अपि अन्तर्भवति। अतः तस्य यथा अकारस्य विवृतत्वं भवति, तद्वद् हकारस्यापि विवृतत्वं भवति। किञ्च अत्र अकारस्य संवृतत्वं वक्तुं न शक्यते। कुतः? यतः एषा प्रक्रियादशा वर्तते। समीचीनं। तत्र अयुणित्यतः आरभ्य अ इति सूत्रात् पूर्वं यत्र कुत्रापि अस्य अकारस्य चर्चा भवति, तत्र अयम् अकारः विवृतः एव। समीचीनम्। अ इत्यस्य असिद्धत्वात् प्रक्रियादशायाम् अस्य संवृतत्वं न भवति। तेन विहितस्य संवृतत्वं तु अस्माकं कृते वर्तते, ये अ इति सूत्रं जानन्ति। समग्रापि अष्टाध्यायी तु अ इति सूत्रमेव न जानाति, तर्हि तेन विहितं संवृतकार्यमपि न जानाति इति च विषयः अस्माभिः पूर्वं पठित एव। समीचीनम्। अस्तु, तर्हि कथयति उभयोः उच्चारणस्थानसमानता अपि वर्तते, अपि च तत्र प्रयत्नसमानता अपि वर्तते। अनयोः उभयोः एव समानता खलु अपेक्षिता तुल्यास्य प्रयत्नं सवर्णम् इत्यस्य सूत्रस्य कृते। अतः द्वयोः सावर्ण्यं प्राप्तम्।
प्राप्तमेव अस्ति, अग्रे निषेधः वक्ष्यते इति स्मरन्तु। अनयोः सवर्णसंज्ञा तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन प्राप्तं वर्तते, नाम सवर्णत्वं प्राप्तं वर्तते, परन्तु सः तत्सवर्णत्वं नापेक्षितं। किमर्थं नापेक्षितम् इति उत्तरं भवतां मनस्सु यदि उत्पन्नं वर्तते तर्हि प्रतीक्षन्ताम्, अचिरादेव तस्य निवारणं प्रश्नस्य नाम जिज्ञासायाः समाधानं भविष्यति। समीचीनं। केन च निषेधः क्रियते इत्यपि जिज्ञासायाः तत्र समाधानम् अचिरेण एव भविष्यति। तदर्थम् अग्रे सूत्रारम्भः एव पृथक् करिष्यते। अग्रे व्याख्याता किं कथयति तत् पश्यामः। अस्तु, अकारहकारयोः तु सवर्णसंज्ञा कथं भवति इति उक्तवान्। इदानीम् अकुहविसर्जनीयानां कण्ठः इति यदुक्तं तत्र इतोपि परस्परं सावर्ण्यम् अस्ति वा न वा इति परिशीलयन्नस्ति। कथयति अकारस्य तत्र अकुहविसर्जनीयानां कण्ठः इत्यस्मिन् सूत्रे अकारस्य हकारस्य तु सावर्ण्यं लब्धम्। इदानीं तत्र अन्येपि ये विद्यमानाः सन्ति तान् अपि परिशीलयन्नस्ति, नाम केषां केषां परस्परं सवर्णसंज्ञा अस्ति इति। कथयति अकारस्य कवर्गेण तु न सावर्ण्यप्रसक्तिः। एवं खलु, अकारस्य हकारेण सह सवर्णसंज्ञा अस्तु भवति, वक्तुं शक्यते, यतः सर्वं समानम् अस्ति। परन्तु तस्मिन् एव शिक्षासूत्रे येषां सर्वेषाम् उच्चारणस्थानं कण्ठः वर्तते तत्र अकारस्य अपि च कवर्गेण, कवर्गः अपि तत्र पठितः खलु, कु कु इति पठितम् आसीत् खलु, अकुह इति, तत्र कु इत्यनेन कवर्गः गृह्यते। अतः कवर्गेण तु न सावर्ण्यप्रसक्तिः, नाम अकारस्य कवर्गस्य च परस्परं सावर्ण्यप्रसक्तिः न भवति, नाम सवर्णसंज्ञा न भवति इत्यर्थः। कुतः न भवति तत्र कारणं कथयति। कण्ठस्थानसाम्ये सत्यपि, नाम उभयोः उच्चारणस्थानं समानं वर्तते सत्यं, परन्तु सति उच्चारणस्थाने अपि विवृतस्पृष्टप्रयत्नभेदात्, नाम अत्र प्रयत्नभेदः वर्तते। अकारस्य तु प्रयत्नः आभ्यन्तरप्रयत्नः वर्तते विवृतः, कवर्गस्य तु आभ्यन्तरप्रयत्नः भवति स्पृष्टः। कुतः? यतः कादयोमावसानाः स्पर्शाः इति अचिरेण इति अस्माभिः सद्यः एव पठितं वर्तते। तत्र च स्पृष्टं प्रयत्नं स्पर्शानां भवति इति उक्तमेव अस्ति। अतः कवर्गेण सह अकारस्य सवर्णता नास्ति इति अग्रे कथयति। तर्हि अन्ये के सन्ति तस्मिन् शिक्षासूत्रे? अ कु ह विसर्जनीयाः। तत्र अकारस्य हकारस्य च परिशीलनं कृतम्, अनयोः सवर्णसंज्ञा भवति, प्राप्ता वर्तते, परन्तु सापि नापेक्षिता, अग्रे वारणीया अस्ति। कवर्गेण तु अकारस्य सवर्णसंज्ञा एव न भवति। कुतः? आभ्यन्तरप्रयत्नभेदः अस्ति। अवशिष्टः कः इति चेत् विसर्जनीयः, यः च अकुह विसर्जनीयानां कण्ठः इति सूत्रे पठितः। विसर्जनीयश्च कण्ठस्थानीयः भवति, अतः तस्य परिशीलनं क्रियते। किम् अस्य विसर्जनीयस्य अकारेण सह सवर्णसंज्ञा भवति वा न वा इति। अतः कथयति व्याख्याता अग्रे, विसर्जनीयस्य तु अकारोपरि शर्षु च पाठस्य उपसङ्ख्यातत्वेन विवृतत्वे अपि तेन अकारस्य न सवर्णसंज्ञा कुतः प्रयोजनाभावात् इति। एतां पङ्क्तिम् अहं बोधयामि, भवन्तः एतां पङ्क्तिं न अवगतवन्तः नाम ये प्रथमतया शृण्वन्तः सन्ति ते कदाचित् अवगतवन्तः अपि स्युः, परन्तु पूर्णतया कदाचित् नापि अवगतवन्तः यदि, तर्हि बोधयामि, पश्यन्तु। वयं किम् अधुना परिशीलयन्तः स्मः? अकारस्य विसर्जनीयस्य चापि यथा अकारस्य हकारस्य सवर्णसंज्ञा भवति तद्वद् सवर्णसंज्ञा भवति वा न वा इति अस्माभिः विचार्यमाणम् अस्ति अधुना। तर्हि कथयति विसर्जनीयस्य तु तत्र अकारोपरि, नाम अय्युण इति सूत्रम् अस्ति किल,
तत्र यः पठितः अकारः तस्मात् उपरि तस्य पाठः क्रियते। समीचीनं, नाम विसर्जनीयस्य मया ह्यः अपि उक्तमासीत्, किञ्चित् भवतां बुद्धौ बीजोत्पत्तिः कृता आसीत्। नाम विसर्गः, जिह्वामूलीयः, उपध्मानीयः, अनुस्वारः, एतेषां स्थानं कुत्र भवति? अपि च अनुनासिकः अपि एवमेव वर्तते। ते पञ्चजनाः सन्ति। कति जनाः सन्ति एते? पञ्चजनाः। एकः अस्ति विसर्गः, अपरः अस्ति अनुस्वारः, तृतीयः अस्ति जिह्वामूलीयः, चतुर्थः अस्ति उपध्मानीयः, पञ्चमः अस्ति अनुनासिकः। एते कुत्र तिष्ठन्ति? एते प्रत्याहारसूत्रेषु एतेषां कुत्र स्थानम् अस्ति इति चेत् प्रयोजनं दृष्ट्वा तत्र शास्त्रे एतेषां स्थानद्वयं भवति। अपि च एतेषां नामान्तरं भवति अयोगवाहाः। एते पञ्च अयोगवाहाः भवन्ति। किमर्थम् एतेषां नाम अयोगवाहाः इति भवति तत्सर्वं वयम् अग्रे पठिष्यामः, यदा एतेषां विषये विस्तरेण चर्चा करिष्यते। समीचीनं। सद्यः एतेषां पञ्चानाम् अयोगवाहः इति नाम भवति। अतः तेषु पञ्चसु अयोगवाहेषु एकः विसर्गः अपि भवति। अतः तस्य विसर्गस्य अथवा एतेषां पञ्चानामपि क्व पाठः क्रियते इति चेत् कथयति अकारोपरि। क एषः अकारः इति चेत् तत्र वारणसामाम्नायिकेषु अर्थात् प्रत्याहारसूत्रेषु तत्र प्रथमं यत् प्रत्याहारसूत्रम् अयुण् इति, तत्र च यः अ इति वर्णः वर्तते तस्य अवर्णस्य उपरि, नाम तस्य सविधे एव किञ्चित् एते पञ्च अपि जनाः भवन्ति। के जनाः? एते ये परिगणिताः अस्माभिः अधुना: विसर्गः, अनुस्वारः, जिह्वामूलीयः, उपध्मानीयः, अनुनासिकश्च। परन्तु विशेषः एषः, एते पञ्च न दृश्यन्ते। भवन्तः चिन्तयेयुः, किं भोः व्याकरणशास्त्रे अपि तादृशं मेजिक् भवति वा? ऐन्द्रजालिकाः भवन्ति वा वैयाकरणाः अपि इति चेत् तथा न। परन्तु कश्चन सिद्धान्तः अस्ति वैयाकरणानां गृहे। तञ्च सिद्धान्तं भवन्तः अग्रे पठिष्यन्ति। सद्यः इदमेव अत्र चिन्तयन्तु। एते अकारस्य उपरि तत्रैव भवन्ति। अकारस्य पृष्ठभागे किञ्चित् तस्य एव अकारस्य पुच्छं गृहीत्वा तत्रैव स्थितवन्तः भवन्ति। अर्थात् वयमपि प्रत्याहारसूत्रेषु एव अन्तर्भवामः। वयमपि इतः बहिः न स्मः। अतः अस्मान् अपि भवन्तः अत्र अचवर्णेषु एव अवगच्छन्तु। वयं न दृश्यामहे इति कृत्वा अस्माकं पाठः एव सूत्रकारेण न कृतः इति नास्ति। सूत्रकारः अत्र अतीव चातुर्येण अस्मान् अत्र पृष्ठे, अकारस्य पृष्ठे स्थापितवान् अस्ति। साक्षात् वयं न पश्यामः कुतः अस्माकम् अग्रे अकारः अस्ति। नाम साक्षात् वयं न दृश्यामहे, अस्माकं दर्शनं न भवति, परन्तु वयम् अत्रैव स्मः इत्येव चिन्तयन्तु भवन्तः। अतः किं कथयति? अकारोपरि इति एकमुक्तं, नाम अकारस्य उपरि एव एतेषां परिगणनं, नाम तत्रैव स्थितिः भवति। एवं तर्हि अकारोपरि एते भवन्ति इति कृत्वा एते अच प्रत्याहारे अन्तर्भवन्ति एव खलु। अकारेण सह इमे सन्ति यदि, तर्हि अच प्रत्याहारे नाम स्वरेषु एतेषां परिगणना भवति इति कश्चन विषयः, कश्चन पक्षः। तर्हि एकं स्थानम् इदं परिकल्पितं वर्तते एतेषां पञ्चानां शास्त्रे। एते सर्वेपि सिद्धान्ताः महाभाष्यात् ज्ञायन्ते। तत् कथं क्व ज्ञास्यन्ते अस्माभिरपि, तदर्थं किञ्चित् प्रतीक्षा कर्तव्या। अधुना श्रोतव्यं तावदेव। अस्तु, अग्रे कथयति। शर्षु च पाठस्य उपसङ्ख्यातत्वेन, नाम एतेषां पञ्चानां यत्र विसर्गोऽपि अस्ति तेषाम् अकारोपरि पाठस्य उपसङ्ख्यानं कृतं वर्तते। उपसङ्ख्यानं नाम वचनं कृतं वर्तते। नाम एतेषाम् एते सर्वेपि तत्र उपसङ्ख्याताः वर्तन्ते, अर्थात् परिगणिताः वर्तन्ते इत्यर्थः। अपि च कुत्र? शर्षु च शर्वर्णाः भवन्ति। श, ष, स, एवं खलु? एते त्रयः वर्णाः शर्वर्णाः भवन्ति। श, ष, सर् एतेन
अत्र सूत्रे शर् प्रत्याहारः खलु निर्मितः भवति। अतः शरः के श ष स ते त्रयः भवन्ति शरः। अतः तेषु शर्षु एते तत्रापि पठ्यन्ते। अकारस्य उपरि अपि एते वर्तमानाः सन्ति। एतेषाम् एव एकं डबल् रोल् शर्षु नाम श ष स एतेषां मध्ये अपि अस्ति। नाम एते पञ्चजनाः तत्रापि वर्तन्ते। अतः किमर्थम् उभयत्र अनयोः एतेषां पञ्चानां विसर्जनीयादीनां परिगणनं स्थानद्वये कुतः कृतं वर्तते इति चेत् तदपि रहस्यं गच्छता कालेन भवन्तः स्पष्टीकरिष्यन्ति। समीचीनं। यतः भवतां मनस्सु अयमपि शङ्का जाता स्यात्, कदाचित् जाता स्याद् वा न जानामि। हयवरट् इत्यत्र पठितः हकारः, पुनश्च हल् इत्यस्मिन् सूत्रे अपि पठितः हकारः। किं प्रयोजनम् एकस्य एव वर्णस्य वारद्वयेन पठनेन, वारद्वयस्य तस्य पाठेन किं प्रयोजनम् इति चेत् तानि सर्वाणि प्रयोजनानि अपि गच्छता कालेन भवन्तः स्फुटीकरिष्यन्ति। अपि च तत्र एवमेव एते अपि स्थानद्वये पठ्यन्ते। अयुण् इति सूत्रे अकारस्य उपरि अपि एतेषां पाठः क्रियते, शर् प्रत्याहारे अपि एतेषां पाठः मन्यते। समीचीनम्। अतः किं कथयति, शर्षु च पाठस्य उपसङ्ख्यातत्वेन विवृतत्वे अपि, नाम यदि अकारस्य उपरि एतेषां पाठः कृतः तर्हि एते अच प्रत्याहारे अन्तर्भवन्ति एव खलु। यदा अकारः स्वयमेव यदा अच प्रत्याहारे अन्तर्भवति तर्हि यस्य आश्रयस्य कारणेन एते तत्र तिष्ठन्ति सः कः, अकारः, तर्हि तस्य आश्रयभूतस्य अकारस्य धर्मः अपि एतेषु सर्वेषु प्रविष्टः भवति वा न वा? भवत्येव। अतः अकारस्य अज्धर्मत्वं यदि वर्तते तर्हि एतेषां पञ्चानामपि अज्धर्मत्वं भवति। समीचीनम्। एवमेव शर्षु यदि पाठः वर्तते एतेषां शरः के श ष स ते के इति चेत् ते व्यञ्जनरूपाः, हलरूपाः, न तु स्वररूपाः। अतः तत्र यदा एते सङ्गतिं कुर्वन्ति, नाम तैः सह यदा एते मिलन्ति गत्वा के शरः, तदा नाम एते विसर्जनीयादयः पञ्च, तदा एते व्यञ्जनरूपाः भवन्ति। अतः शास्त्रे पक्षद्वयम् अपि वर्तते। विसर्जनीयादयः एते पञ्चयोगवाहाः प्रयोजनं दृष्ट्वा स्वरकोटौ अपि परिगण्यन्ते। अपि च शर्षु पाठत्वेन व्यञ्जनानां श ष स इति व्यञ्जनानां सङ्गत्या व्यञ्जनकोटौ अपि इमे अन्तर्भवन्ति। एतेषां स्वरत्वम् आदाय शास्त्रे कानिचन कार्याणि क्रियन्ते, शब्दान् वाख्यानसम्बन्धीनि, किञ्च एतेषामेव व्यञ्जनत्वम् आदायापि कानिचन विशिष्टानि कार्याणि शास्त्रे क्रियन्ते। तेषाञ्च कार्याणां स्पष्टता अनुपदमेव अग्रे भविष्यति। अस्तु, तर्हि यदि अकारोपरि एतेषां पाठः कृतः तर्हि एते अचः अपि सन्ति एव खलु। अचः यदि सन्ति तर्हि स्वरत्वम् अपि येषां वर्तते एव खलु। स्वरत्वं यदि अस्ति तर्हि स्वरत्वात् एतेषां विवृतः इति आभ्यन्तरप्रयत्नः अपि अस्ति एव खलु इति चेत् इदानीम् उभयोः कयोः, अकारस्य एतेषां पञ्चानां च अथवा एतेषु विद्यमानस्य विसर्जनीयस्य, अस्माकं प्रधानः विचारः तु अत्र केवलः विसर्जनीयम् आदाय प्रचरति। प्रसङ्गवशात् मया अन्येषामपि विषये अत्र उक्तं, तदपि कदाचित् भवतां लाभाय भविष्यति। अस्तु, तर्हि अकारस्य विसर्जनीयस्य च उच्चारणस्थानसाम्यम् अस्ति। अकारस्य उपरि एव विसर्जनीयस्यापि पाठः कृतः अस्ति इति कृत्वा विवृतत्वम् अपि तस्य वर्तते इति चेत् तर्हि अनयोः द्वयोः अपि सवर्णसंज्ञा प्राप्ता भवति खलु इति चेत् तत्र उच्यते। नाम विवृतत्वेपि तेन केन, विसर्जनीयेन अकारस्य न सवर्णसंज्ञा, नाम अकारस्य सवर्णसंज्ञा अत्र न उच्यते। कुतः न उच्यते? अग्रे कथयति, प्रयोजनाभावात्।
प्रयोजनम् एव नास्ति। समग्रे अखिलेऽपि शास्त्रे तत्र विसर्जनीयस्य अकारस्य च परस्परं सवर्णसंज्ञायाः यत्किमपि प्रयोजनं नास्त्येव। अतः तत्र सवर्णसंज्ञा अत्र न उच्यते। कुतः? यतः एतेषां व्यञ्जनत्वमपि अस्ति शर्षु। अतः व्यञ्जनत्वात् तत्र शशसाः ऊष्माणः विवृतम् ऊष्माणां स्वराणाम् अस्तु सत्यं। शर्षु यदि अन्तर्भूताः भवन्ति तर्हि ऊष्मधर्मः एतेषु प्रविशति। ऊष्मधर्मकारणादपि एतेषां सवर्णत्वं न भवति खलु। कुतः? यतः इचुयशानां तालु उच्चारणस्थानभेदः भवति। अतः शर्षु यदि पाठः मन्यते तदा तु तत्र सर्वथापि उच्चारणस्थानभेदेन सवर्णसंज्ञा न भवति। परन्तु अकारस्य उपरि पाठसामर्थ्यात् अत्र सवर्णसंज्ञा जायमाना आसीत् कण्ठस्थानसाम्यात् प्रयत्नसाम्यात् च। परन्तु सा सवर्णसंज्ञा अत्र नाम निष्प्रयोजिका, तस्याः प्रयोजनमेव नास्ति इति कृत्वा अनयोः सवर्णसंज्ञायाः विचारः एव व्यर्थः। अतः सवर्णसंज्ञा न इत्येव आहत्य उच्यते। अस्ति चेदपि तत्र यत्किमपि प्रयोजनं नास्ति। अस्तु, अग्रे कथयति। ततश्च अकारस्य हकारेण सावर्ण्यं परिशिष्यते इति भावः। नाम अकुहविसर्जनीयानां कण्ठः इति, अपि च तत्र विवृतम् ऊष्मणां स्वराणां च इति इत्यनयोः द्वयोः नियमयोः पर्यालोडनेन ज्ञायते यत् अपि च तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य प्रवृत्त्या ज्ञायते यत् अकारस्य हकारस्य च एव तत्र सवर्णसंज्ञा भवति इत्यर्थः। समीचीनम्। इति सवर्णसंज्ञा प्राप्ता वर्तते, परन्तु एषा सवर्णसंज्ञा तत्र नापेक्षिता इत्यस्मिन् विषये तु अग्रे वक्ष्यते। नाम अनयोः सवर्णसंज्ञायाः स्वीकारे का अनिष्टता, तस्याः अनिष्टतायाः तत्र विचारः तु अस्माभिः विस्तरेण अग्रे करिष्यते। भवतु। इदानीम् एतावता मूले या पङ्क्तिः उक्ता, का उक्ता? अकारहकारयोः इत्यादि या दीर्घा पङ्क्तिः उक्ता, तस्यां पङ्क्तौ प्रथमस्य पदस्य अकारहकारयोः इत्यस्य तत्र विवरणं कृतं। सर्वेण अपि पदेन सह, अकारहकारयोः इति पदेन सह अपि, इकारशकारयोः इत्यनेन पदेन सह अपि, ऋकारशकारयोः इत्यनेन पदेन सह अपि, लुकारसकारयोः इत्यनेन पदेन सह अपि तत्र अन्ते यद् पदत्रयम् उक्तं, मिथः सावर्णे प्राप्ते इति पदत्रयस्य सम्बन्धः सर्वेण अपि पदेन सह अस्ति। अर्थात् आहत्य पङ्क्तेः अर्थः कथम् अवगन्तव्यः? अकारहकारयोः मिथः सावर्णे प्राप्ते, एवमेव इकारशकारयोः मिथः सावर्णे प्राप्ते, एवमेव ऋकारशकारयोः मिथः सावर्णे प्राप्ते, एवमेव लुकारसकारयोः मिथः सावर्णे प्राप्ते। एवं रीत्या पङ्क्तेः समन्वयनं कर्तव्यं वर्तते। परन्तु व्याख्याता अस्मान् बोधयन्नस्ति यत् अत्र विद्यमानानाम् अथवा विद्यमानयोः अनयोः कथं सावर्ण्यं प्राप्तं भवति इति व्याख्यात्रा अस्माकं कृते सूच्यमानम् अस्ति। समीचीनम्। इतः परम् अग्रे किम् उक्तं तत् पश्यन्तु। मूले उक्तम् इकारशकारयोः, तत्रैव इङ्गितं कुर्वन् अस्ति व्याख्याता, इकारशकारयोः इति, एवं खलु। अनयोः अपि तत्र सावर्ण्यं प्राप्तम् अस्ति। तत् सावर्ण्यं कथं प्राप्तम् अस्ति इति एतं विषयं वयम् अग्रिमे पाठे पठिष्यामः। अतः एतावानेव विचारः अस्माभिः अद्य अस्मिन् पाठे कृतः। तर्हि वयं सद्यः ऋलुवर्णयोः तत्र सवर्णसंज्ञां तु पठितवन्तः एव स्मः। आहत्य सवर्णसंज्ञानन्तरं
तत्र काचिद् अव्यवस्था जायमाना भवति, तस्याः अव्यवस्थायाः परिहारं वयम् अग्रे पठिष्यामः। परन्तु सा अव्यवस्था कथं जायमाना अस्ति इति आदौ सम्यक् अवगन्तव्यं, ततः परमेव समग्रापि स्पष्टता भविष्यति। अस्तु इति। एवञ्च अत्र संज्ञाप्रकरणस्यास्य 28 पाठस्य उपसंहरणं भवति। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।